हरिः ओम श्री गुरुभ्यो नमः। These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 28 श्लोका 10 तरुण अम्बुद सुन्दरः तदा त्वं तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिः उत्थितः अम्बुराशेः ननु धन्वन्तरिः उत्थितः अम्बुराशे ननु धन्वन्तरिरुत्थितोऽम्बुराशेः ननु धन्वन्तरिरुत्थितोऽम्बुराशेः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशे तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अमृतं कलशे वहन् कराभ्याम् अखिल आर्तिं हर मारुतालयेश अखिलार्तिं हर मारुतालयेश अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश।